श्रीमद् वाल्मीकिरामायणम् अरण्यकाण्डम् द्वादशः सर्गः। सप्रविश्याश्रमपदम् लक्ष्मणे राघवानुजः, अगस्त्यशिष्यमासाद्य वाक्यमेतद्दुवाचः। राजा दशरथो नाम ज्येष्ठस्तस्य सुतो बली, रामः प्राप्तो मुनिम् द्रष्टुम् भार्यया सह सीतया। लक्ष्मणेन नाम तस्याहम् भ्राता त्ववरजोधितः, अनुकूलश्च भक्तश्च यदि ते श्रोत्रमागतः। अनुकूलश्च भक्तश्च यदि ते श्रोत्रमागतः, ते वयं वनमत्युग्नम् अप्रविष्टाः पितृशासनात्। द्रष्टुमिच्छामहे सर्वे भगवन्तं निवेद्यताम्। तस्य तद्वचनं श्रुत्वा लक्ष्मणस्य तपोधनः, ततेत्युक्त्वा अग्निशरणम् अप्रविवेश निवेदितुम्। सप्रवेश्य मुनिश्रेष्ठं तपसा दुष्प्रदर्शनम्। कृताञ्जलिरुवाचेदं रामागमनमञ्जल अञ्जसा, यतोक्तं लक्ष्मणेनैव शिष्योऽगस्त्यस्य सम्मतः। पुत्रौ दशरथस्मे येमौ रामौ रामे लक्ष्मण एव च, रामो लक्ष्मण एव च। पुत्रौ दशरथस्येमौ रामो लक्ष्मण एव च। प्रविष्टावाश्रमपदं सीतया सह भार्यया, द्रष्टुं भवन्तमायातौ शुश्रूषार्थमरिन्दमौ। यदत्रनान्तरं तत्त्वम् आज्ञापयितुमर्हसि, ततः शिष्यादुपश्रुत्य प्राप्तं रामं स लक्ष्मणम्। वैदेहीं च महाभागामिदं वचनमब्रवीत्, दिष्ट्या रामाश्चिरस्याद्य द्रष्टुं मां समुपागतः। मनसा काङ्क्षितं ह्यस्य मयाप्यागमनं प्रति, गम्यतां सत्कृतो रामः सभार्यः सह लक्ष्मणः। प्रवेश्यतां समीपं ने किमसौ न प्रवेशितः, एवमुक्तस्तु मुनिना धर्मज्ञेन महात्मना। अभिवाद्याब्रवीच्छभ्य असभीच्छभ्यस्थे ततेति नियताञ्जलिः। तदा निष्क्रम्य सम्भ्रान्तः शिष्यो लक्ष्मणमर् अब्रवीत्, कोऽसौ रामो मुनिं द्रष्टुं मेषु प्रविशतु स्वनम्। ततो गत्वा श्रमपदं शिष्येन सह लक्ष्मणः, दर्शयामास काकुत्स्थं सीतां च जनकात्मजां। तं शिष्यः प्रश्रितं वाक्यम् अगस्त्यवचनं ब्रुवन्, प्रावेशयद्य यथा न्यायं सत्कारार्हं सुसत्कृतं। प्रविवेश ततो रामः सीतया सह लक्ष्मणः, प्रशान्तहरिणा कीर्णम् आश्रमं ह्यवलोकयन्। स तत्र ब्राह्मणस्थानम् अग्निस्थानं तथैव च, विष्णोस्थानं महेन्द्रस्य स्थानं चैव विवस्वतः। सोमस्थानं भगस्थानं स्थानं कौबेरमेव च, धातुर्विधातुस्थानं च वायोस्थानं तथैव च, स्थानं च पाशहस्तस्य वरुणस्य महात्मनः। स्थानं तथैव गायत्र्या वसूनां स्थानमेव च, स्थानं च नागराजस्य गरुडस्थानमेव च, कार्तिकेयस्य च स्थानं धर्मस्थानं च पश्यति। ततः शिष्यैः परिवृत्तो मुनिरप्यभिनिष्पतत्। तं ददशाग्रतो रामो मुनीनां दीप्ततेजसम्, अब्रवीद्वचनं वीरो लक्ष्मणं लक्ष्मीवर्धनम्।
बहिर्लक्ष्मण निष्क्रामत् यगस्त्यो भगवान् ऋषिः औदार्येणावगच्छामि निधानं तपसामिदम् एवमुक्त्वा महाबाहुरगस्त्यं सूर्यवर्चसं जग्राहापतस्तस्य पादौ च रघुनन्दनः अभिवाद्य तु धर्मात्मा तस्थौ रामः कृताञ्जलिः सीतया सह वैदेह्या तदा रामः सह लक्ष्मणः प्रतिगृह्य च काकुत्स्थम् अर्चयित्वा सनोदकैः कुशलं प्रश्नमुक्त्वा च आस्यतामिति सोऽब्रवीत् अग्निहुत्वा प्रदायाध्याम् अतिथिन् प्रति पूज्य च वानप्रस्थेन धर्मेण स तेषां भोजनं ददौ प्रथमं चोपविश्याथ धर्मज्ञो मुनिपुङ्गवः उवाच राममासीनं प्राञ्जलिं धर्मकोविदम् अग्निं हुत्वा प्रदायाद्यम् अतिथिं प्रतिपूजयेत् अन्यथा खलु काकुत्स्थ तपस्वीतं समुदाचरन् दुःसाक्षीव परे लोके स्वानि मांसानि भक्षयेत् राजा सर्वस्य लोकस्य धर्मचारी महारतः पूजनीयश्च मान्यश्च भवान् प्राप्तः प्रियातिथिः एवमुक्त्वा फलैर्मूलैः पुष्पैश्चान्यैश्च राघवं पूजयित्वा यथा कामं ततोऽगस्त्यस्तमब्रवीत् इद दिव्यं महत्पापं हेमवत्वव्रिभृषितं वैष्णवं पुरुषव्याघ्रनिर्मितं विश्वकर्मणा अमोघः सूर्यसङ्काशां ब्रह्मदत्तश्च शरोत्तमः धनोगणमहेन्द्रेण तूणीचाक्षव्यसायकौ सम्पूर्णौ निशितैर्बाणै ज्वलितन्रिवरापावकैः महाराज कोशो अयम् असिद्धेम विभूषितः अनेन धनुषा राम हत्वा सङ्ख्ये महासुरान् आजघार श्रियं दीप्तां पुरा विष्णुर्दिवौकसां तद्धनुस्तौ च तूनीं च शरं खड्गं च मानद जयाय प्रतिगृह्णीष्व वज्रं वज्रधरो यथा एवमुक्त्वा महातेज समस्तं तद्वरायुधं धत्वा रामाय भगवान् अनगस्त्य पुनरब्रवीत् इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे द्वादशः सर्गः।